श्री गुरुभ्यो नमः। हरि ओम। जय श्री वेदम वेदम वंदे जगद्गुरुम। अभी हम दुर्गा सूक्त, ये जो दुर्गा सूक्त है, सभी इस विषय को समझे और सभी जानते हैं कि जो नवरात्रि में शरद नवरात्रि हो या वसंत नवरात्रि हो, किसी में भी इस दुर्गा सूक्त का उपयोग सभी लोग करते हैं। लेकिन इसमें स्वर है, इस स्वर को ध्यान रख के ध्यान में लेके पढ़ेंगे तो अच्छा रहेगा। इसलिए स्वर के ऊपर ध्यान रखना अनिवार्य है। अनुदात्त उदात्त स्वरित, और हम जैसा उच्चारण दे रहे हैं उस उच्चारण को आप सुन करके पढ़ेंगे तो आपको आयास ना लेके अनायास से आपको हर मंत्र हर स्वर आपको समझ में आएगा। इसलिए और हर घर में जो स्त्रियां हैं उनके लिए अनिवार्य है ये सूक्त। क्यों? ये स्त्री स्वरूप है, दुर्गा स्वरूप है, और माँ जो लक्ष्मी सरस्वती दुर्गा और जितने भी स्त्री स्वरूप देवताएं हैं उनका स्वरूप है दुर्गा सूक्त। इसलिए आप श्रद्धा से भक्ति से इस सूक्त को अध्ययन करें। और हमारा जो हिंदू धर्म है, वेद है, वेद को आगे बढ़ाने के लिए हर घर में पहुंचाने के लिए आप लोग प्रयत्नरत रहे और इस सूक्त का अध्ययन क्रम से ले जाने के लिए हम प्रयत्न करेंगे और आप लोग भी प्रयत्न करें। जय श्री वेदम। ओम जात वेद से सुनवाम सोमम् अरातीयतः निदहति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यः अस्मान्
स्वस्तिभिः अस्मान् स्वस्तिभिः अस्मान् स्वस्तिभिः अतिदुर्गाणि विश्वा अतिदुर्गाणि विश्वा अतिदुर्गाणि विश्वा पूश्च पृथ्वी पूश्च पृथ्वी पूश्च पृथ्वी बहुलान उर्वी बहुलान उर्वी बहुलान उर्वी भवतोकाय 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 तनयाय शय्योः तनयाय शय्योः तनयाय शय्योः विश्वानिनो दुर्गः विश्वानिनो दुर्गः विश्वानिनो दुर्गः जातवेदः सिन्धुम् जातवेदः सिन्धुम् जातवेदः सिन्धुम् ननावा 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 दुरितातिपर्षि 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 अग्ने अत्रिवन्मनसा अग्ने अत्रिवन्मनसा अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् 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 बोध्यविता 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 तनूनाम् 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 पृतनाजितगुम् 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 सहमानम् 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 उग्रमग्निम् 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 हुवेम परमात् हुवेम परमात् हुवेम परमात् सधस्थात् सधस्तात् सधस्तात् सधस्थात् सधस्तात् सधस्तात् स नः पर्षदति स नः पर्षदति स नः पर्षदति दुर्गाणि विश्वा दुर्गाणि विश्वा दुर्गाणि विश्वा क्षामद्देवः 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 अतिदुरितात्यग्निः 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 प्रत्नोषिकमीड्यः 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 अध्वरेषु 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 सनाच्च होता सनाच्च होता सनाच्च होता नव्यश्च सत्सि नव्यश्च सत्सि नव्यश्च सत्सि स्वाञ्चाग्ने स्वाञ्च आग्ने स्वाञ्च आग्ने तनुवं पिप्रयस्व तनुवं पिप्रयस्व तनुवं पिप्रयस्व अस्मभ्यं च अस्मभ्यं च अस्मभ्यं च सौभगमायजस्व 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 गोभिर्जुष्टम् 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 अयुजो निषिक्तः अयुजो निषिक्तः अयुजो निषिक्तः अयुजो निषिक्तम् अयुजो निषिक्तम् अयुजो निषिक्तम् तवेन्द्रविष्णोः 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 अनुसञ्चरेम अनुसञ्चरेम
नाकस्य पृष्ठं नागस्य पृष्ठं नागस्य पृष्ठम् अभिसंवसानः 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 वैष्णवीन् लोकम् वैष्णवीं लोकम् इहमादयन्ताम् इहमादयन्ताम् कात्यायनाय विद्महे कात्यायनाय विद्महे कन्याकुमारी धीमहि कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् ॐ जातवेदसे सुनवामः सोमम् ॐ जातवेदसे सुनवामः सोमम् ॐ जातवेदसे सुनवामः सोमम् अरातीयतो निदहाति वेदः अराति यतो निदहति वेदः स नः पर्षदति दुर्गाणि विश्वा स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीम् तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टाम् वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः सुतरसितरसे नमः अग्ने त्वं पारयानव्यः अग्ने त्वं पारयानव्यः अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनया यशयोः विश्वानि नो दुर्गः जातवेदः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिपर्षि सिन्धुन्न नावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानः अग्ने अत्रिवन्मनसा गृणानः अस्माकं बोध्यविता तनूनाम्
अस्माकं बोध्यभिता तनूना पृतनाजितगुं सहमानमुग्रम् पृतनाजितगुं सहमानमुग्रम् पृतनाजितगुं सहमानमुग्रम् अग्निगुं हुवेम परमात्सधस्तात् अग्निगुं हुवेम परमात्सधस्तात् अग्निगुं हुवेम परमात्सधस्तात् स नः पर्षदति दुर्गाणि विश्वा स नः पर्षदति दुर्गाणि विश्वा स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः क्षामद्देवो अतिदुरितात्यग्निः क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीड्यो अध्वरेषु प्रत्नोषि कमीड्यो अध्वरेषु प्रत्नोषि कमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि सनाच्च होतानव्यश्च सत्सि सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्व स्वाञ्चाग्ने तनुवं विप्रयस्व स्वाञ्चाग्ने तनुवं विप्रयस्व अस्मभ्यं च सौभगमायजस्व अस्मभ्यं च सौभगमायजस्व अस्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् गोभिर्जुष्टमयुजो निषिक्तम् गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम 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 नाकस्य पृष्ठमभिसंवसानः नाकस्य पृष्ठमभिसंवसानः नाकस्य पृष्ठमभिसंवसानः वैष्णवीन् लोक इह मादयन्ताम् वैष्णवीन् लोक इह मादयन्ताम् वैष्णवीन् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि कात्यायनाय विद्महे कन्याकुमारि धीमहि कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् ॐ जातवेदसे सुनवामसो ममरति यतो निदहति वेदः ॐ जातवेदसे सुनवामसो ममराति यतो निदहति वेदः ॐ जातवेदसे सुनवामसो ममराति यतो निदहति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्
दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतोकाय तनयाय संयोः पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनयाय शय्योः पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नाव दुरितातिपर्षि विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नाव दुरितातिपर्षि विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नाव दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् पृतनाजितगुं सहमान मुग्रमग्निगुं हुवेम परमत्सधस्तात् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमत्सधस्तात् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमत्सधस्तात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमेड्यो अध्वरेषु सनाच्च होत नव्यश्च सत्सि प्रत्नोषि कमेड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि प्रत्नोषि कमेड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्व स्मभ्यं च सौभगमाय जस्व स्वाञ्चाग्ने तनुवं पिप्रयस्व स्मभ्यं च सौभगमाय जस्व स्वाञ्चाग्ने तनुवं पिप्रयस्व स्मभ्यं च सौभगमाय जस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णो रनुसञ्चरेम गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इहमादयन्तम् नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इहमादयन्ताम् नाकस्य पृष्ठमभिसंवसानो वैष्णवीन् लोक इहमादयन्ताम्
कात्यायनाय विद्महे कन्याकुमारी धीमहि कात्यायनाय विद्महे कन्याकुमारी धीमहि कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् ॐ जातवेदसे सुनवमसो ममराति यतो निदहति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भव तोकायतनया यशंयोः विश्वानि नो दुर्गः जातवेद सिन्धुन्न नावदुरिताति पर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमत्सधस्थात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्से स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषक्तं तवेन्द्रविष्णो रनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवील्लोक इह मादयन्तं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ जातवेदसे सुनवमसो ममराति यतो निदहति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः मग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनया यशंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावदुरिताति पर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमत्सधस्थात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः
प्रत्रोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्व स्वभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवील्लोक इह मादयन्तम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।